श्री गणेशाय नमः। अथ त्रिचत्वारिंशोऽध्यायः। सूत उवाच श्रूयतां ऋष्य सर्वे शिवज्ञानं यथा श्रुतं कथयामि महागृहं परमुक्तिस्वरूपकं कनारकुमारनाम व्यासस्य कपिलस्य च एतेषां च समाजे तेनिश्रितय समुदाहतम् इति ज्ञानं सदा ज्ञेयं सर्वशिवमयं जगत् शिव सर्वमयो ज्ञेयं सर्वज्ञेन विपश्यता आबृहत्तृणपर्यन्तं यत्किञ्चिददृश्यते जगत् तत्सर्वशिव एवासीत् सदेवः शिव सदेवः शिव उच्यते यदेच्छा तस्य जायेत तदा च क्रियते त्विदं सर्वस एव जानाति तं न जानाति कच्छन यद् रचित्वा स्वयं तच्च प्रविश्य दूरतः स्थितः न तत्र न प्रविष्टोऽसौ निर्लिप्तशितस्वरूपवान् यथा च ज्योतिषस्येव जलादौ प्रतिबिम्बता वस्तुतो न प्रवेशो वे तथैव च शिव स्वयम् वस्तुतस्तु स्वयं सर्वक्रमो हि भासते शुभः अज्ञानं च मते भदो न सत्य न च द्वयं पुनः दर्शनेषु च सर्वेषु मतिभेद प्रदर्श्यते परं वेदान्नितनो नित्य मधेतं प्रतीचष्यते स्वस्यापंशस्य जीवोऽशोऽहविद्धामोहितो वश अन्योऽहमिति जानाति तया मुक्तो भवेत् शिव सर्वव्याप्य शिव साक्षात् व्यापकः सर्वजनतुषु चेतनाचेतनेषुऽपि सर्वत्र शङ्करः स्वयम् उपायं यः करोत्यस्य दर्शनाथ विचक्षण वेदान्तमार्गमाश्रित्य तदर्शनफलं लभेत् यथाग्निव्यापकश्चेव काष्ठे काष्ठे च तिष्ठति यो विमन्थति तत्काष्ठं स पश्यत्य संशयम् भक्त्यादिसाधनानि हि यः करोति विचक्षणा स विपश्यत्यवश्यम् तं शिवं नात्र संशय शिव शिव शिवः शिव नान्यदस्तीति किञ्चन भ्रान्तया नानस्वरूपो हि भासते शङ्कर सदा यथा समुद्रमृचेव सुवर्णमत्वा पुनः उपाधितो हि नानात्वं लभते शङ्करस्तथा कार्यकारणयो भेदो वस्तुतो न पर्वतते केवलं भ्रान्तिबुद्ध्येव तद्भावे स नश्यति
तदा बीजात् परोऽहक्ष नानात्वं हि प्रकाश्येत अन्ते च बीजमेव स्यात् ततः परोक्ष नश्यति ज्ञानी च बीजमेव स्यात् प्ररोह विकृतिमता तन्निवृत्तो पुनः ज्ञानी नात्र कार्या विचारणा सर्वशिव शिव सर्वो नास्ति भेदक्ष कच्चन कथं च विविधं पश्यत्येकत्वं च कथं पुनः यथेकं चैव सूर्याख्यं ज्योतिनानाविधं जने जलादौ च विशेषेण दृश्यते तथैव सर्वत्र व्यापकश्चैव स्पर्शत्वं न विभज्यते तथैव व्यापको देवो बध्यते न कचित्स्वे साहंगारस्तथा जीवस्त न मुक्तः शंकर स्वयं जीवस्तु च कर्मभोगी निलिप्त शंकरो महान् यथेकं च सुवानदी मिलितिं रजतादिना अल्पमूल्यं प्रजायेत तथा जीवोपयायुतं यथेव सुवानदी शारादे शोधितं शुभं पूर्ववन्मूल्यतां याति तथा जीवोऽपि संस्कृते प्रथमं सद्गुरुं प्राप्य भक्तिवास संनिवतः शिवबुद्ध्या करोत्युच्चे पूजनं स्मरणादिकं तद्बुद्ध्या देहतो याति सर्वपापदिकोमला तदा ज्ञानं न नश्येत ज्ञानभाजायते यदा तदा अहङ्कारनिमुक्तो जीवो निर्मलबुद्धिमान् शङ्करस्य प्रसादेन यतिशङ्करतां पुनः यथादर्श स्वरूपे च स्वीयं रूपं प्रदर्श्यते तथा नो सर्वत्र शम्भुं पश्यतीति सुनिश्चितं जीवन्मुक्तं स एवासो देहं क्षीण शिवे मिलेत् प्रारब्धवशगो देहस्त दभिन्नो ज्ञानवान् मतः शुभं लब्ध्वा न हर्षेत कप्ये लब्धा शुभं नहि द्वनदेषु समता यस्य ज्ञानवान्युच्येत हि सः आत्मयोगेन तत्त्वानां मत्वा च विवेकतः अथा शरीरतोयाय चक्षिरं मुक्तिमिच्छता सदाशिवो विलीयेत मुक्तो विरहमेव च ज्ञानमूलं तथा ज्ञात्मयं तस्य भक्ति शिवस्य च भक्तेक्ष प्रेम सम्प्रोक्तं प्रेमणक्ष श्रवणं तथा श्रेवणा चापि सत्संग सत्संगा च गुरुबुध संपन्ने च तथा ज्ञानं मुक्तो भवति निश्चितम् इति चेत् ज्ञानवान्यो वेशभूमिं सदा भजेत् अन्यया च भक्तया वे यतो शम्भुं भजेत् पुनः
अन्ते च मुक्तिमायाति नात्र कार्या विचारणा अतोऽधिको न देवोऽस्ति मुक्तिप्राप्ते च शङ्करात् शरणय शरणं प्राप्य यश्चैव संसारद्विनिवर्तते इति मे विविधं वाक्य ऋषीणां च समागते निश्रित्य कथितं विप्रा धियाधार्य प्रयतन्तः प्रथमं विष्णवे दत्तं शम्भुना लिङ्गसम्मुखे विष्णुना भ्रमाणे दत्तं भ्रमाणां सन्तादिषु नारदाय दत्तो प्रोक्तम् तज्ज्ञानं सनकादिभिः व्यासाय नारदेनोक्तं तेन महं कृपालुना मया चैव भवध्यक्ष भवदिलोकहेतवे स्थापनीयं प्रयत्नेन शिवप्राप्तिकरं च तत् इति वर्ष समाख्यातम् यत पृष्ठोऽहं मुनीश्वरा गोपनीयं प्रयत्नेन किमन्य च छोतुमिच्छत व्यासुवाच एतत् श्रुत्वा तु ऋष्य आनन्दं परमं गता हर्षगद्गवाचा नत्वा ते तुष्टुमुमुहुः ऋष्य उचः व्यास शिष्य नमस्तेस्तु धन्यसत्त्वं शैव सत्मः श्रावितं न परं वस्तु शैवं ज्ञानमनुत्मम अस्माकं चेतसो भान्ति गर्ता हि कृप्या तव सन्तुष्टा शिव सज्ञानं प्राप्य तव तो विमुक्तिदम् सुतुवाच नास्तिकाय न वक्तव्यमश्रदाय शठाय च अभक्ताय महेशस्य न चाशु शूषवे द्विजा इतिहासपुराणी वेदशास्त्राणि चास्कृत विचार्योद्धृत्य तत्सारम् महं व्यासेन भाषितम् एतत् श्रुत्वा होकवारं भवेत् पापं हि भस्मसात् अभक्तो भक्तिमाप्नोति भक्तस्य भक्तिवर्धनम् पुनः श्रुते च शुद्धिमुक्ति सुधक्ति मुक्ति स्याच्च श्रुते पुनः तस्मात् पुनः पुनः श्राव्यं भुक्ति मुक्तिफलेप्सुभिः आवृत्य पच्चकार्य समुद्दिश्य फलं परं तत् प्राप्नोति न संदेहो व्यासस्य वचनं त्रिवदन् न दुर्लभं हि तस्यैव येनेदं श्रुतमुत्तमम् पञ्चकृत्वस्तदावृत्त्या लभ्यते शिवदर्शनम् पुरातनाक्षराजानो विप्रवेशाक्ष सद्मः इन्द्रं श्रुत्वा पञ्चकृत्वो धिया सिद्धिं परां गता श्रोषतोऽध्यापि यच्छेदं मानवो भक्तितत्परो विज्ञानं शिवसंज्ञं वे भुक्तिं मुक्तिं लभे च सा व्यासुवाच इति त्वच्चनं श्रुत्वा परमानन्दमागता समानचुक्षुते सूतं नानावस्तुभिरादरात् नमस्कारे सत्त्वेश्चैव स्वस्तिवाचनपूर्वकम् आशिभिव दयामासु सन्तुष्ट
श्रीछन्न संशयात् परस्परं च सन्तुष्टा सूतस्ते च सुबुद्धय शम्भुं देवं परं मत्वा नमन्ति सम्भजन्ति च एतत् शिवसुविज्ञानं शिवस्याति प्रियं महत् भुक्तिमुक्तिप्रदं दिव्यं शिवभक्तिं विवर्धनम् इयं हि सहिता पुण्या कोटिरुद्रया परा चतुर्थीश पुराणस्य कथितां मे मुदावः एतां यः शृणुयादत्या श्रावयेद्वा समाहितः स भुक्तवेहाखिलान् भोगानन्ते परगतिं लभेत् इति श्री शिवमहापुराणे चतुर्विंशतिसहस्रव्ययासिक्यां संहितायां तदन्तर्गतायां चतुर्थ्या संहितायां ज्ञाननिरूपणं नाम चत्वारिंशोऽध्यायः सप्तयं चतुर्थ्यकोटिरुद्रसंहिता ॐ नमः शिवाय शिवजी सदा सहाय ॐ नमः शिवाय गुरुजी सदा सहाय जय गुरुजी।